अथ श्रीललिताकवचं सनत्कुमार उवाच। अथ ते कवचं देव्या वक्ष्ये नवरतात्मकं, येन देवासुरनर जयी स्यात् साधकः सदा। सर्वतः सर्वदात्मानं ललिता पातु सर्वगा, कामेशी पुरतः पातु भगमाली त्वनन्तरम्। दिशं पातु तथा दक्ष पार्श्वं मे पातु सर्वदा, नित्यक्लिन्नाथ भेरुण्डा दिशं मे पातु कौणपीम्। तथैव पश्चिमं भागं रक्षताद्वह्निवासिनी, महावज्रेश्वरी नित्या वायव्ये मां सदावतु। वामपार्श्वं सदा पातु इति मे ललिता, ततः महेश्वरी दिशं पातु त्वरितं सिद्धिदायिनी। पातु मामूर्ध्वतः शश्वत् देवता कुलसुन्दरी, अधो नीलपताखाख्या विजया सर्वतश्च माम्। करोतु मे मङ्गलानि सर्वदा सर्वमङ्गला, देहेन्द्रियमनःप्राणान् ज्वालामालिनि विग्रहा। पालयत्वनिशं चित्ता चित्तं मे सर्वदावतु, कामात् क्रोधात् तथा लोभान् मोहान् मानान् मदादपि। पापान् मां सर्वतः शोकात् संशयात् सर्वतः सदा, असत्यात् क्रूरचिन्तातो हिंसातश्चौरतस्तथा। स्थैमित्या च सदा पातु प्रेरयन्त्यः शुभं प्रति, नित्या षोडश मां पातु गजारूढा स्वशक्तिभिः, तथा हयसमारूढाः पातु मां सर्वतः सदा। सिंहारूढास्तथा पातु पातु वृक्षगता अपि, रथारूढाश्च मां पातु सर्वतः सर्वदारिणी। तार्क्ष्यारूढाश्च मां पातु तथा व्योमगताश्च ताः, भूतघाः सर्वगाः पातु पातु देव्यश्च सर्वदा। भूतप्रेतपिशाचाश्च परकृत्यादिकान् गदान्, द्रावयन्तु स्वशक्तीनां भूषणैरायुधैर्मम। गजाश्वद्वीपी पञ्चास्य तार्क्ष्यारूढाखिलायुधाः, असङ्ख्याशक्तयो देव्यः पातु मां सर्वतः सदा। सायं प्रातर्जपे नित्या कवचं सर्वरक्षकं, कदाचिन्नाशुभं पश्येत् सर्वदानन्दमस्थितः। इत्येतत् कवचं प्रोक्तं ललिताया शुभावहं, यस्य सन्धारणान्मर्त्यो निर्भयो विजयी सुखी। इति श्रीबृहन्नारदीयपुराणे पूर्वभागे तृतीयपादे बृहदुपाख्याने 89तमोऽध्याये श्रीललिताकवचम्।